श्री गुरुभ्यो नमः। परिभाषेन्दुशेखर ग्रंथे इतः पूर्वं प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम् इति परिभाषा पठिता पाठिता च। ततः समनन्तरपरिभाषा अस्ति प्रत्ययग्रहणे च अपञ्चम्याः इति। तस्य वाक्यस्य अवतारिका वाक्यं विद्यते। येन विधिः इति सूत्रे भाष्ये एतद् घटक तदन्तविध्यपवादः पठ्यते। पूर्वं प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम् इति पठितं। संक्षेपेण अस्माभिः इदं ज्ञेयं, पाणिनिसूत्रे यत्र प्रत्ययः निर्दिश्यते, प्रत्ययम् उद्दिश्य किञ्चित् कार्यं विधीयते अथवा प्रत्ययः निमित्तत्वेन आश्रीयते, तत्र तदादि तदन्त इति अंशद्वयम् उपस्थितं भवति इति। तदादि इत्यंशस्य कोऽर्थः, तदन्त इत्यंशस्य कोऽर्थः इति इतः पूर्वं विवृतम्। संक्षेपेण यदि वक्तव्यं, यदि कश्चन प्रत्ययः सूत्रे निर्दिश्यते, विधीयते, तत्र विधीयमानप्रत्ययविषये अयं न्यायः नास्ति, अपि तु उद्देश्यत्वेन अथवा निमित्तत्वेन यत्र प्रत्ययः आश्रीयते तत्र पाणिनिः प्रत्ययं निर्दिशति। अस्माभिः तावत् तत् प्रत्यय प्रकृत्यादिक तत् प्रत्ययान्तः शब्दः ग्राह्यः। तत्प्रत्यय प्रकृत्यादिकः इति अयमेव तदाद्यंशः इत्युच्यते। तत्प्रत्ययान्तः इति अयमंशः तदन्तांशः इति उच्यते। एवञ्च सूत्रे यत्र यत्र प्रत्ययग्रहणं तत्र तदादि इति अंशस्य तदन्त इत्यंशस्य इति उभयोः उपस्थितिः भवति इति पूर्वं दृष्टं। तत्र इदं ज्ञेयं, तदादि तदन्त इति उभाभ्यामपि पदाभ्याम् एकः एव शब्दः निर्दिश्यते इति ज्ञेयम्। इदानीं तत्र सु इति निर्दिश्यते, तर्हि सुप्रकृत्यादिक सुप्रत्ययान्तः इत्युक्ते सुप्रकृत्यादिकः कः? राम इति। सुप्रत्ययान्तः कः? रामः इत्येव। एवञ्च सुप्रकृत्यादिकः रामः इति, सुप्रत्ययान्तः रामः इत्यपि। एवञ्च पूर्वत्र प्रकृतिं विना अथवा प्रकृत्या साकं पूर्वत्र बहवः शब्दाः यदि भवेयुः, तेषां शब्दानाम् अपि अत्र योजनं न कर्तव्यम् इति, तदर्थं तेषां शब्दानां निवृत्त्यर्थमेव तदादि इति अंशः स्वीकृतः। इतः पूर्वं देवदत्तश्चिकीर्षति इति तत्र पाठितं। सन् इति विद्यते, सन् धातुः इति विद्यते, अथवा सन्नन्तः धातुः इति विद्यते। सन्नन्तः कः इति पृष्टे देवदत्त सुचिकी कृ स इति सम्पूर्णः सन्नन्तः। अस्माकं तावत् देवदत्त कृ इति धातोः पूर्वत्र विद्यमानः त्यक्तव्यः, कृ इत्यारभ्य एव अस्माभिः स्वीकर्तव्यं। तदर्थं किं कृतं? तदादिः। तदादिः नाम तत्र सन्प्रत्ययस्य यः आदिः, सन्प्रत्ययस्य या प्रकृतिः विद्यते, तत् प्रकृत्यादिकः शब्दः इत्युक्ते पूर्वत्र कोऽपि कस्यापि शब्दस्य निवेशनं प्राप्तिः न भवति। एवञ्च कृस् कृस। उत्तरत्र तावत् बहवः शब्दाः नैव आगच्छेयुः अस्मिन् उद्देश्ये इति कृत्वा सन्नन्तः इति स्वीकृतम्। एवञ्च सन् प्रकृत्यादिकः कः? कृस इति। सन्नन्तः कः? कृस इत्येव। एवञ्च द्वाभ्यां शब्दाभ्याम् इत्युक्ते द्वाभ्याम् अंशाभ्याम् एक एव शब्दः निर्दिश्यते, एकमेव शब्दस्वरूपं निर्दिश्यते। पूर्वत्र कस्यापि शब्दस्य अप्रवेशाय तदादि इति अंशः, परत्र कस्यापि शब्दस्य अप्रवेशः अस्तु इति तदर्थं तदन्तांशः इति अंशद्वयम्। एवञ्च उभयत्र पिधानं जातं तावदेव, तत् अस्माभिः दृष्टं। परन्तु
तत्र तदादि अंशः तदन्तांशः इति अंशद्वयम् उपस्थितं भवति इति उक्तं किल प्रत्ययग्रहणवेलायां। तत्र कुत्रचित् तदन्त इत्यंशः न उपस्थितः भवति इति तस्य कुत्र इत्युक्ते तदपवादत्वेन कश्चन विषयः पठितः। येन विधिः इति सूत्रे भाष्ये किम् एतद्घटक एतत् इति पूर्वतनपरिभाषा प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य इति तत्र तदन्त इति तद्घटकं परिभाषाघटकं पदं तदादि इति एकं तदन्त इति एकं तयोर्मध्ये एतद्घटक तदंशविधेः अपवादः इत्युक्ते तदन्त इत्यंशस्य अपवादः पठ्यते। इत्युक्ते कुत्रचित् तदन्तांशः न उपस्थितः भवति इति सारः। परिभाषास्वरूपं प्रत्ययग्रहणे च अपञ्चम्याः इति विद्यते किल तत् न पञ्चम्याः इति निषेधत्वेन स्वीकुर्मः। तर्हि पञ्चम्याः प्रत्ययग्रहणे न इत्येवम् अन्वयः। पञ्चम्याः इति तावत् पञ्चमी विभक्तिः तत्र पञ्चमी इति विभक्तिः तर्हि विभक्त्यन्तं ग्राह्यम्। अत्र एव पञ्चमी शब्देन पञ्चमी प्रकृत्यादिक पञ्चम्यन्तात् इति अर्थः पञ्चम्याः इति शब्दस्य एव। पञ्चम्याः इत्यत्र पञ्चमी इति शब्दस्य पञ्चमी विभक्तिप्रत्ययः अर्थः। पञ्चम्याः इत्यत्र ङसि प्रत्ययः श्रूयते। एवञ्च पञ्चम्याः इति पञ्चमी प्रकृत्यादिक पञ्चम्यन्तात् इति स्वीकर्तव्यं। तादृशशब्दात् परत्र सूत्रे यदि कोऽपि प्रत्ययः गृह्यते निर्दिश्यते उपादीयते उच्चार्यते तर्हि तस्य प्रत्ययस्य विषये न भवति किं न भवति तदन्तांशः न उपस्थितः भवति। तदाद्यंशः तावत् उपस्थितः भवत्येव। यत्र पञ्चम्यन्तात् परः पश्यतु तत्र अपञ्चम्याः इति पञ्चमी इति विद्यते परिभाषायाम् अर्थविवरणवेलायां पञ्चम्यन्तात् इति अन्त्यशब्देन साकं निर्देशः। एवञ्च पञ्चमी प्रकृत्यादिक पञ्चम्यन्त तस्मात् इत्यदर्थं तत्र ङसि प्रत्ययः विद्यते। पञ्चम्यन्तात् परत्र प्रत्ययः कोऽपि प्रत्ययः किमर्थं स्वीक्रियते इत्युक्ते कार्यान्तरविधानाय किञ्चित् कार्यं तावत् विधीयते तदर्थं प्रत्ययः आद्रियते स्वीक्रियते। प्रत्ययः कार्यान्तरविधानाय परिगृह्यते तत्र न किं न तदन्तविधिः न। उदाहरणं किं यथा रदाभ्यां निष्ठातो नः इत्यत्र प्रथमं रदाभ्यां निष्ठातः पूर्वस्य च दः इति अस्ति। तत्र र इति रेफः द इति दकारः। एवञ्च रेफदकाराभ्याम् इत्येव सामान्यतया स्वीकुर्मः। रेफात् दकाराच्च परत्र कः स्यात् निष्ठा तकारः स्यात्। रदाभ्यां निष्ठातः तस्य तकारस्य निष्ठातः तः इति षष्ठी एकवचनं। निष्ठातः दः निष्ठातः नः इति प्रथमा एकवचनं। तर्हि रेफात् अथवा दकारात् परत्र निष्ठासम्बन्धी यदि तकारः विद्यते तर्हि तस्य तकारस्य स्थाने नकारः भवति। कुत्र इदानीं शीर्णं जीर्णम् इति स्वीकरोतु। जीर्णं जृवयोहानौ इति धातुः। तत्र जीर्त इति रूपं विद्यते जीर्त। इदानीं जीर् इत्यत्र रेफः विद्यते ता इति निष्ठा तक्तवतु निष्ठा इति निष्ठा विद्यते। तस्य अवयवः प्रथमतकारः विद्यते। रदाभ्याम् इति पञ्चमी विभक्तिः। एवञ्च रेफात् अव्यवहितपरत्र तकारः विद्यते रदाभ्यां तस्मादिति उत्तरस्य। एवञ्च अव्यवहितपरत्र तकारः विद्यते तस्य आदिः विद्यते तकारः निष्ठातः तस्य नकारः। तर्हि जीर् तकारस्य स्थाने नकारे जीर्ण नत्वे कृते जीर्ण जीर्णम् इति भवति। एवमेव दकारस्य विषये अपि भिद् इक्तप्रत्ययः भिद् दकारः अस्ति
अव्यवहितपरत्र निष्ठा तक्ता अस्ति, तस्य अवयवः तकारः, नकारे कृते भिद् न इति भवति। पूर्वस्य च दः इति उक्तत्वात् तस्य दकारस्य अपि स्थाने एकः नकारः आगच्छति, तर्हि भिन् न भिन्न, भिन्नं छिन्नम् इति एवं भवति। अत्र पश्यतु, निष्ठा इति शब्दः विद्यते। निष्ठा इति कस्य नाम? तक् तवतु इति उभयोः प्रत्यययोः नाम विद्यते, उभयोः प्रत्यययोः नाम। तर्हि इदमपि प्रत्ययग्रहणमेव। तस्मिन् दिने उक्तवान्, साक्षात् प्रत्ययविशेषं निर्दिश्य प्रत्ययविशेषं निर्दिशति कुत्रचित्। सुप् इत्यादिकं प्रत्ययविशेषनिर्देशाः। प्रत्ययसामान्यनिर्देशः इति प्रत्ययः इति प्रत्ययशब्दस्य उच्चारणम्, अथवा अत्र तक् तवतु इति उभयोः प्रत्यययोः मिलित्वा निष्ठा इति नाम, तादृशनिष्ठा इति संज्ञायाः ग्रहणम्, एवमपि प्रत्ययनिर्देशः भवति। कुत्रचित् निर्देशः प्रत्यय अप्रत्यय उभय सामान्यनिर्देशः भवति इति तथा उक्तम्। इदानीं रदाभ्याम् इति सूत्रे निष्ठा इति तक् तवतु इति प्रत्ययद्वयमेव निष्ठाशब्देन निर्दिश्यते। तर्हि निष्ठा इति एतत् प्रत्ययनिर्ग्रहणमेव। तर्हि गतपरिभाषया वस्तुतः कीदृश अर्थः कर्तव्यः? निष्ठा प्रकृत्यादिक निष्ठा इति निष्ठाशब्दस्य अर्थः कर्तव्यः। तर्हि सूत्रस्य अर्थः कथं स्यात् इत्युक्ते, रेफात् अथवा दकारात् परत्र निष्ठा प्रकृत्यादिक निष्ठा प्रत्ययान्तशब्दः यदि स्यात् निष्ठा, तदवयवीभूतस्य तकारस्य नकारः भवति इति सूत्रार्थः स्यात्। तर्हि किं स्यात्? इष्टं न सिद्ध्येत्, अनिष्टं सिद्ध्येत्। कथम्? इदानीं पश्यतु, इतः पूर्वं किम् उक्तं? जीर्न भिन्न इति उक्तं। जीर् न भिद् न, जीर् इति रेफः विद्यते, भिद् इति रेफः विद्यते, परत्र ता इति इक्तप्रत्ययः विद्यते। परन्तु इदानीं सूत्रस्य अर्थः कः इत्युक्ते, निष्ठा प्रकृत्यादिक निष्ठा प्रत्ययान्तः शब्दः परत्र स्यात् इति, तस्य अवयवीभूतस्य तकारस्य एव नकारः इति। इदानीं जीर् न इत्यत्र जीर् ता इत्यत्र ता इति निष्ठा एव, न तु निष्ठा प्रकृत्यादिक निष्ठा प्रत्ययान्तः। ता इति केवलं निष्ठा प्रत्ययः एव। अस्माभिः कथम् अर्थः वर्णितः? निष्ठायाः या प्रकृतिः विद्यते सा पूर्वत्र स्यात्, परत्र निष्ठा स्यात्। एतादृश शब्दः एव निष्ठाशब्दस्य अर्थः। सूत्रे विद्यमाननिष्ठाशब्दस्य अयम् अर्थः। एवञ्च जीर्त भिद्युत इत्येव केवलं निष्ठा विद्यते, न तु निष्ठा प्रकृत्यादिक निष्ठा प्रत्ययान्तम् इति कारणात् तत्र तकारस्य नकारः न भवति, इष्टं न सिद्ध्यति। अनिष्टं दृशत्तीर्णः, दृशदं तीर्णः दृशत्तीर्णः इत्युक्ते शिलां तीर्णः इति कोऽपि अर्थः। तत्र दृशदिति दकारान्तः, तीर्ण इति विद्यते। अत्र पश्यतु, दृशद् इति दकारः विद्यते, परत्र तीर्ण इति विद्यते किल, सः शब्दः निष्ठाप्रग वस्तुतः तीर्ण तदेव न सिद्ध्यति। तत्र किं भवति? तीर्ता इति स्यात्, त्रिप्लवनतरणयोः इति तस्य तावत् तीर् इति रूपं, तदनन्तरं तावत् ता इति प्रत्ययः तीर्ता, दृशद् तीर्ता इत्यवस्थायां दृशद् इति दकारः विद्यते, तीर्ता इति सः समुदायः समूहः शब्दः निष्ठा प्रकृत्यादिकः, निष्ठा ता प्रत्ययः तस्याः प्रकृतिः तृ धातुः, सः आदौ विद्यते निष्ठा प्रकृत्यादिकः। निष्ठा प्रत्ययान्तः ता इति प्रत्ययः अन्ते विद्यते। एवञ्च तीर्त इति अयं शब्दः निष्ठा प्रकृत्यादि निष्ठा प्रत्ययान्तः विद्यते इति कारणात् अस्य अवयवीभूतः तकारः विद्यते किल, धातु तकारः, तीर्ण इति तीर् तकारः, तस्य नत्वं स्यात्, तस्य एव नत्वं स्यात्। अस्माकं तत् न इष्टं। तर्हि अनिष्टस्थाने अनिष्ट कस्मिंश्चित् लक्ष्ये कुत्र दृशत्तीर्ण इति तस्मिन् लक्ष्ये तकारस्य नत्वं स्यात्, तत् न इष्टं। भिदुत तीर् जीर्त इत्यत्र नकारमिष्टं, तत् न सिद्ध्येत्। कदा?
सूत्रे विद्यमान प्रत्ययस्य सर्वत्र यदि प्रत्ययप्रकृत्यादिक प्रत्ययान्तः इति अर्थः स्वीक्रियते तर्हि एवम् अनिष्टं स्यात्। अतः वयं किं कुर्मः, तदन्तांशस्य उपस्थितिः मास्तु। किं कारणं, प्रत्ययग्रहणे च अपञ्चम्याः। इदानीं निष्ठा इति प्रत्ययः सूत्रे निर्दिष्टः। कथं निर्दिष्टः इत्युक्ते पञ्चम्यन्तात् परत्र निर्दिष्टः। इत्युक्ते रदाभ्यां निष्ठा इति। तर्हि कः अभिप्रायः, लक्ष्ये रेफात् अथवा दकारात् यदि निष्ठा स्यात् इत्येवम् उक्तम्। एवं रीत्या पञ्चम्यन्तपदं निर्दिश्य ततः परत्र यदि प्रत्ययः गृह्यते तदानीं तदादीति अंशः एव उपस्थितः भवति, तदन्तांशः उपस्थितः न भवति। तर्हि प्रकृते कुत्र रदाभ्यां निष्ठातोनः इति सूत्रे तदादीति अंशः एव उपस्थितः भवति। एकः विषयः। तदादीति सोऽपि अंशः, तदादीति अंशः उपस्थितः किल, तम् अंशं प्रति सूत्रे निर्दिश्यमानः पञ्चम्यन्तः शब्दः विशेषणं भवति। तर्हि तदादे तदा तत्र पृथक् पृथक् वयं वदामः। रेफात् तदादि, दात् तदादि इत्युक्ते रेफात् इत्येतत् तदादि इत्येतत् प्रति विशेषणम्। एवञ्च तदादेः इति एतदपि पञ्चम्यन्तं कुर्मः। तर्हि रात् रेफात् तदादेः इत्यस्य रेफान्तात् तदादेः इत्यर्थः। दात् तदादेः इत्यस्य दान्तात् तदादेः। कः अर्थः, पूर्वं तावत् इदानीं निष्ठा इति प्रत्ययः स्वीक्रियते। यत्र प्रत्ययः स्वीक्रियते ते तदादीति अंशः। तदादि इत्यत्र तावत् तच्छब्देन तस्य प्रत्ययस्य प्रकृतिः ग्राह्या इति उक्तम्। एवञ्च अत्र प्रत्ययः कः, निष्ठा। तस्य निष्ठा प्रत्ययस्य प्रकृतिः का इत्युक्ते भिदु इत्येव। एवञ्च दान्तात् तदादेः इत्यस्य निष्ठाप्रत्ययस्य या प्रकृतिः तां प्रकृतिम् आदित्वेन प्रकल्प्य यः शब्दसमुदायः विद्यते सः दकारान्तः स्यात्। प्रकृते भिदुत इत्यत्र निष्ठाप्रत्ययः कस्याः प्रकृतेः विहितः सः प्रत्ययः इत्युक्ते भिदु इति प्रकृतेः। एवञ्च भिदु इति प्रकृतिम् आदित्वेन प्रकल्प्य एकः समुदायः, कः, भिदु इत्येव। भिदु इत्येव तदादिः विद्यते। किञ्च भिदु तत् कथं विद्यते, दान्तः विद्यते। एवञ्च दान्तः तदादिः कः इति पृष्टे भिदु एव। दान्तात् तदादेः, तस्मात् परत्र इत्युक्ते भिदु इत्येतादृशात् परत्र यदा निष्ठातकारः तस्य नत्वम् इत्युक्ते भिदु न दकारस्य च नत्वे कृते भिन्नमिति रूपं सिद्ध्यति। जीर्ण इत्यत्रापि एवमेव। रेफान्तात् तदादेः परत्र, रेफान्तं किं, जीर्, तत् कथं विद्यते, तदादि विद्यते। तदादि नाम निष्ठाप्रत्ययस्य या प्रकृतिः तां प्रकृतिम् आदित्वेन प्रकल्प्य विद्यते समुदायः, जीर् इति। तस्मात् परत्र विद्यमानस्य तकारस्य नत्वं भवति, तर्हि जीर्ण इति सिद्ध्यति। एवञ्च तदन्तांश एताद् पञ्चम्यन्तात् परत्र यदा प्रत्ययः कार्यान्तरविधानाय, किं कार्यम् अत्र इत्युक्ते निष्ठायाः अवयवीभूततकारस्य नत्वं विधीयते इति एकं कार्यं। पूर्वत्र विद्यमानस्य दकारस्य च नत्वं विधीयते इति अन्यत् कार्यम्। एवञ्च अत्र निष्ठा उद्देश्य तत्र उद्देश्यं किं, वस्तुतः वास्तविक उद्देश्यं तावत् तकारः एव कस्य, परन्तु अवयवित्वेन तकारस्य अवयवित्वेन कः अस्ति, निष्ठा अस्ति। कुत्रचित् भिद् इत्यत्र दकारस्य एव नकारः भवति, तदानीम् इदं तावत् नैव उद्देश्यं भवति। अतः कार्यान्तरविधानाय इत्युक्ते प्रत्ययः केनापि प्रकारेण गृहीतः भवतु, नाम साक्षात् उद्देश्यत्वेन गृहीतः वा भवतु, उद्देश्य अवयवित्वेन निर्दिष्टः वा भवतु, अथवा उद्देश्यं प्रति निमित्तत्वेन वा निर्दिष्टः भवतु, किञ्चित् कार्यं विधीयते। प्रकृते रदाभ्यां निष्ठातो नः पूर्वस्य च दः इत्यत्र कार्यद्वयं विधीयते। तत्र किं
तकारमुद्दिश्य नकारः विधीयते पूर्वत्र विद्यमानं च वर्णम् उद्दिश्य नकारः विधीयते इति नकारद्वयं विधीयते। एवञ्च अस्मिन् अंशे अस्मिन् एतादृशसूत्रे कुत्र पञ्चम्यन्तात् परः परत्र यत्र प्रत्ययः कार्यान्तरविधानाय आश्रीयते तत्र तदादि इति अंशः एव उपस्थितः भवति। स च अंशः प्रत्ययेन सह तस्य न अन्वयः इति तदपि वदति। यथा रदाभ्यां निष्ठातो नः इत्यत्र तेन दृशत्तीर्ण इत्यादौ धातुतकारस्य न नत्वम् एवं तदन्तांशः न उपस्थितः इति स्वीकारात् धातुतकारस्य न नत्वम्। तदन्त इत्यंश अनुपस्थितावपि इदानीं तदन्त इत्यंशः न उपस्थितः तदादि इत्यंशस्य उपस्थितौ तदादि इत्यंशः उपस्थितः उपस्थितस्य तदादि इत्यंशस्य विशेष्यत्वं सूत्रे श्रूयमानस्य रदाभ्याम् इति रा इत्यस्य द इत्यस्य च विशेषणत्वं तेन किं भवति रेफदान्तात्। इदानीं वस्तुतः सूत्रस्य मया आरम्भे तावत् रेफात् दकाराच्च परत्र विद्यमानस्य इति उक्तं। वस्तुतः कथं वर्णनीयं सिद्धान्तपक्षे रेफान्तात् तदादेः दकारान्तात् तदादेः अव्यवहित परत्र विद्यमानस्य निष्ठा प्रत्ययस्य अवयवीभूतः यः तकारः तस्य नकारः इत्येवं रीत्या अर्थः वर्णनीयः। रेफदान्तात् परस्य निष्ठा तस्य इत्यर्थः इति न दोषः। तदंश अनुपस्थितो मानाभावात् अन्यः वदति अन्यः कश्चन ननु सूत्रे प्रत्ययग्रहणे च अपञ्चम्याः इति विद्यते किल। पञ्चम्याः प्रत्ययग्रहणे न इति तत्र विद्यते। तर्हि यत्र पञ्चम्यन्तात् परः प्रत्ययः गृह्यते तत्र तदादि इति अंशः न उपस्थितः भवति इति तदाद्यंशस्य निषेधः इति भवता उक्तं न तत्सारि तदन्त इत्यंशस्य न उपस्थितिः इति निषेधः भवता उक्तः। तदन्त इत्यपि न तदादि इत्यंशः अपि उपस्थितः न भवति इति उभयोः अपि निषेधः भवतु। तदन्तांशस्यापि निषेधः तदाद्यंशस्यापि निषेधः अंशद्वयमपि निषिद्धं भवतु इति कश्चन पृच्छति। तदानीं वदति न तदादि इति अंशस्य उपस्थित्या दोषः नास्ति। तदन्तांशः यदा उपस्थितः भवति तदानीमेव दोषः। कः दोषः इदानीं मया प्रदर्शितः। इदानीं तदन्त इत्यत्र तच्छब्देन प्रत्ययः गृह्यते तदादि इति शब्दे तच्छब्देन प्रत्ययस्य प्रकृतिः गृह्यते। सर्वत्र एवं मनसि निधेयं तदादि इत्यत्र तच्छब्देन प्रत्ययः प्रकृतिः गृह्यते तदन्त इत्यत्र तच्छब्देन प्रत्ययः गृह्यते। प्रकृते तदन्त इत्यंशः यदा उपस्थितः भवति तर्हि तत्र पञ्चम्यन्त शब्देन यः निर्दिश्यते तत्र प्रत्ययस्यापि अन्तर्भावः स्यात् तदेव अस्माकं न इष्टं। कुत्र दृशत्तीर्ण इत्यत्र प्रदर्शितम्। एवञ्च तदन्तांशः यदा उपस्थितः भवति तदानीं दोषः भवति। तदाद्यंशस्य उपस्थित्या तस्य एवं रीत्या इदानीं कुत्र तदाभ्याम् इत्यत्र अस्माभिः अर्थवर्णनं कृतं किल तद्रीत्या यदि अर्थः वर्ण्यते तदानीं दोषः नास्ति। एवञ्च मानाभावात् प्रमाणाभावात् तदादि इत्यंशोऽपि अनुपस्थितः भवति तस्यापि निषेधः इति न वक्तव्यं। तद्वदति तदंश अनुपस्थितौ तदंश इत्युक्ते तदादि इत्यंश अनुपस्थितौ मानाभावात् तदन्तांश उपस्थितौ तु उभयोः एकविषयत्वमेव स्यात्। किमर्थं तर्हि यदि तदादि इति अंशः विद्यते इदानीं न्यायाः बहुविधाः सन्ति। इदानीम् एकयोगनिर्दिष्टानां सहवाप्रवृत्तिः सहवानिवृत्तिः इति कश्चन न्यायः पठितः। तद्वत् प्रत्ययग्रहणे तदाद्यंशोऽपि उपस्थितः भवति तदन्तांशोऽपि उपस्थितः भवति इति उक्तत्वात् यदि निषेधः तर्हि उभयोः निषेधः भवतु इत्युक्ते तथा न तदाद्यंशस्य उपस्थित्या दोषः नास्ति इति प्रदर्शितं। केनापि प्रकारेण तदन्तांशः अपि उपस्थितः भवतु तदन्तांश अन्यथा अर्थवर्णनं भवति वा इति चेत् तथा न। यदा तावत् अंशद्वयं तदादीतंशः तदन्तांशः इति उभयं स्वीक्रियते तदानीम् एकः एव विषयः भवेत्।
मया आरम्भे उक्तवत् लक्ष्ये पूर्वत्र कस्यापि शब्दस्य नियोजनं मास्तु इति तदर्थं तदादि इति तदादिशब्दः, परत्र अन्येषां बहूनां शब्दानां योजनं मास्तु इति तदर्थं तदन्त इति अंशः। एवञ्च उभाभ्यामपि अंशाभ्याम् एकः एव शब्दः एकमेव उद्देश्यत्वेन स्वीक्रियते, एक एव निर्दिश्यते। अतः अंशद्वयं यदि उपस्थितं भवति प्रकृते रदाभ्याम् इत्यत्र कथम् अर्थः स्यात् इत्युक्ते इतः प्रथमं पूर्ववक्त् रेफान्तात् दान्तात् तदादेः इति अर्थः न भवति। रेफात् परस्य तदादि तदन्तस्य इत्युक्ते निष्ठा प्रकृत्यादिक निष्ठा प्रत्ययान्तस्य कस्य तीर्ण इत्यादेः अवयवीभूतस्य तकारस्य नकारः इत्येव अर्थः स्यात्। तर्हि दृशत्तीर्ण इत्यादि दृशद् तीर्ण इत्यत्र तीर्ण इति एक एव शब्दः कथमस्ति, स एव तदादिः अपि अस्ति, स एव तदन्तोऽपि अस्ति इति कृत्वा तस्य अवयवीभूतस्य आदितकारस्य नत्वम् इति अनिष्टं स्यात्। तद्वदति तदन्तांशोपस्थितौ तु उभयोरेकविषयत्वमेव स्यादिति दृशत्तीर्ण इत्यादौ दोषः स्यादेव। एवञ्च तदन्तांशस्य एव निषेधः। स्यतासि लृलुटोः इत्यादौ तु लृलुटोः परयोः इत्यर्थे नियमेन अवधि साकाङ्क्षत्वेन उपस्थितधातोः इत्यस्य अवधित्वेन अन्वयात् न तदन्तविधिः। तदनन्तरं स्यतासि लृलुटोः इति विद्यते। स्या इति विकरणप्रत्ययः, तद्वत् तासि इति विकरणप्रत्ययः, उभावपि विकरणप्रत्ययो विधीयेते। कदा? लृलुटोः इति विद्यते। तत्र लृटि लृङि लुटि च एतेषु परेषु स्या इति एवं तासि इति क्रमेण तत्र लृट् प्रत्यये लृङ् प्रत्यये च परे स्या इति विकरणप्रत्ययः, लुट् इति विकरणप्रत्यये परे तावत् तासि एवं रीत्या भवति। तत्र कश्चन पृच्छति, लृ इति प्रत्ययः एव किल, लृ इति सामान्यनिर्देशः, लृट् लृङ् इति उभयोः सामान्यभूतः अंशः लृ इति, तम् अंशं निर्दिशति लृ इति। एवञ्च लृ इति सामान्यनिर्देशः, तद्वत् सः प्रत्ययः लृ इत्यपि प्रत्ययः, लुट् इत्यपि प्रत्ययः। तर्हि प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम् इति तत्र प्रवर्तेत इति कश्चन शङ्कते। किं कारणं? तस्मिन् सूत्रे पञ्चमी निर्देशः नास्ति, स्यतासि लृलुटोः इत्येव विद्यते। तर्हि एकं स्वीकृत्य वयं विचारं कुर्मः। इदानीं लृट् प्रत्ययं स्वीकुर्मः। लृट् प्रकृत्यादिक लृट् प्रत्ययान्ते परे पूर्वत्र यत्र कुत्रापि स्या इति विकरणप्रत्ययः इति अर्थः स्यात्। तर्हि लृट् प्रकृत्यादिक वस्तुतः अस्माकं भविष्यति इत्यत्र भूधातुः, परत्र लृट् प्रत्ययः। इदानीं किं भवति? लृट् प्रत्यये परे मध्ये यदि स्या इति विकरणप्रत्ययः तर्हि भविष्यति इति रूपं सिद्ध्यति। परन्तु अयं किं पृच्छति? लृट् इति प्रत्ययः, तर्हि लृट् प्रकृत्यादिक लृट् प्रत्ययान्ते परे पूर्वत्र स्या इति विकरणप्रत्ययः इति किल अर्थः भवेत्, अनिष्टं किल इति तथा शङ्कते। तर्हि भविष्यति इति एतस्मिन् परे पूर्वत्र स्या इति विकरणप्रत्ययः प्रसज्येत। अतः तत्र तदन्तांशः अनुपस्थितः भवति इति न वक्तुं शक्यते। किं कारणं? तत्र पञ्चमी निर्देशः नास्ति इति शङ्कते। तदानीं वदति न लृलुटोः इति सप्तमी विद्यते, तस्मिन् इति निर्दिष्टे पूर्वस्य इति परसप्तमी इति निर्णयः कृतः। तर्हि लृट् प्रत्यये परे इत्यर्थः। यदि लृट् प्रत्ययः परः तर्हि कस्मात् परः इति नियमेन अवध्याकाङ्क्षा भवेत्। तर्हि तादृश अवध्याकाङ्क्षा पूरणाय धातोः इति पञ्चम्यन्तं पदं तावत् अस्माभिः वक्तव्यम्। एवञ्च तत्रापि पञ्चम्यन्तं पदम् उपस्थितं भवति इति कारणात् तत्रापि तदादि इति अंशस्य एव उपस्थितिः, तदन्तांशस्य न उपस्थितिः इति वदति। अनन्तरं पश्यामः। श्रीगुरुभ्यो नमः।